पुनः समुद्रेभ्यः स्वाहा जे देवा गुणेता स्वाहा जे देवा विश्वदेवाः पचसुभ्यः स्वाहा जे देवा मित्रावरुणेत्राभा वरुणोत्तरः समुद्रेभ्यः स्वाहा नमस्ते हंसे सोतिषे नमस्ते अस्तोषिषे अन्नगोस्मतपत्वहिते पावकसुषिको भव नमस्ते सुविदुतेः नमस्ते तवैतवे ॐ नमस्ते भगवनस्तु नमस्ते यतसो समीहसे रतं विराधय इमा जनाननुष्मागमन्तरुमभुवन्यारण प्रावतजलाप्रत्यसुत्रावधागुसरति ॐ विश्वकर्माय वयं सोमवत्ते तव रुद्रभाग स्वाहा अवरुद्रमधि वयमदेवत्रं भगवतधाम वसु व्यवसायाय ओम भेषजं श्री भेषजं गविष्वाय पुरुषाय भेषजं सुखममेशाय मिश्रं भगवदां भेषजं निविष्टिवर्धनं उर्वारुकबन्धनात् मृत्युर्मुखीयरमामृतादुत्रं भगवदामहे सुगन्धिपतिभेदनं उर्वारुकबन्धनात् मृत्युर्मुखीयरमामृता एतते रुद्रा वसन्तेन प्रोमुदवतोतिः अवतत्तधन्वापिनाकवस तुतिवासा हि सन्तु शिवोतिः वाजिनां वाजवत्तुरक्ष्यस्मान् विश्वदेवाभियस्थो बहुभूतन्माधीनतु प्रजया धनेन वाजे हुं वाजेन सुप्रभूतो बाजे बाजे भूयासुधायुधनिधाय विलोहिताः नमस्तस्तु भगवाः जास्ते सहस्रोहितया हे त्वयोः न्यामशुनिवन्तुदाः सहस्राणि सहस्रो बाहु तव हेतयता सुविशानं भगवन् प्राचीनं घङ्कृति असङ्ख्यातसहस्राणि जेतुरादिभूम्यां सहस्रयोजने अवध्वानि शतमसीः ॐ नमस्ते रुद्रमन्यावाहे नमः बाहुभ्यां कृते नमः जाते रुद्रशिवातमुरापकाशिनिनयन स्मरवा सन्तमया गिरिसन्ताभिचाकशीः युञ्जामि सन्तस्ते विभर्सन्तवे शिवान् गुरुदत्तं कुर्माहिंसी पुरुषं जगत शिवे नमतु सातं गिरिशाधापदामुषि यथा न सद्गुसुमना सत अधवोत ॐ अधवोत विभक्ता प्रथमो दैवोभिष अहिंगुच सर्वान् जम्बयं सर्वाश्च दातु धन्वधराजिव्रं शुभश्रीस्तम्बर अरुण उत बभ्रुसुमङ्गलः जितेन्द्रुद्राभिरुद्रिता ससो वैशङ्गु हेडैमहे ॐ असयो वसपतीन्द्रग्रीवो विरहिताः भूतैनमोपादुसन्नुदुसन्नुदाजसुमयादिनमस्तुग्रीवाय स्वसखाय मृहुसे अर्थो जेयस्य सत्त्वानहत्तेभ्यो करं नमः प्रमुच धनुस्तुभयोरन्त्यजास्त्रिशतप्राता भगो वा विजद्धनुकपर्धिना विशल्यवणवान्त अनेशनैशवोः आहुरस्योः निसङ्गदीः परितेः ॐ जातेः तीनुष्टवस्ते बभूते धनुतया सुनिश्चितया परिभुजा ॐ परिते धनु महेन्द्रस्मानमुदया ईसुदिवारस्मृदेहितम् अवदत्तसंसुसत्यवते श्रीवरुषुणा भवनश्चायुधाय नताय दुष्टमयुभाभ्यां नमो बाहुभ्यां तव धन्नो निमानमान्तमानवज्ञमानुख्यन्तमानुगीतं मानवधि पितरं गतमातुरमानविजस्तमोसोमानुसोमान अजय सूर्यसमान विरानुप्रभावीन वधियभिसन्तसमितं हवामहे नमो हिरण्यबाहो वेसेनानां दिशं च पतये नमो नमः नमो वृक्षेभ्यो हरिकेशेभ्यो वसुनां पतये नमो नमः सुन्दराय दिशमते पथिनां पतये नमो नमः नमो हरिकेशाय पविदीन कृष्णानपतये नमो नमः नमो बभ्रूषाय व्याधिनेनानपतये नमो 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 हस्य जगत्तं पतये नमो नमो रुद्राय तथा इनक्षत्राणपतये नमो नमः सुताय हनुदेवनानां पतये नमो नमो रोहिताय स्तपतये बुद्ध्यानपतये नमो नमः भुवन्तदेवारि वस्कृता औषधीनां पतये नमो नमः नमो मन्त्रिणे वाणिज्याय कक्षाणां पतये नमो नमो श्रीहुषाय पतये पतीनां पतये नमो नमः नमो कुक्षणाय तया धावते सत्त्वानां पतये नमो नमः नमो सोमानाय व्याधीने व्याधिनीनां पतये नमो नमः नमो निषङ्गिने गुहाय तेनां पतये नमो नमः नमो निजरवे परिचराय रण्याणां पतये नमो नमः नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमः नमो दिशङ्गिने श्रुतिमते तस्कराणां पतये नमो नमः सुखायुज्ञानुसते सुतापतये नमो नमः नमो सुपतिपदक्षरव्यवदितानापतये नमः नमो श्रीश्रीगिरिजराय पुरुषाणापतये नमो नमः ईशपदेभ्यो धर्माय विशभो नमो नमः तरुणापतिधरां विशभो नमो नमः सतिवसतिविष्टभो नमो नमः ॐ नमः विष्णुदेभ्यः विजदेभ्यश्च नमो नमः। नमो नमः सोपे स्वपदेभ्यो जागृभ्यस्तवो नमो नमो यानेभ्यो नमो नमः तिष्ठेभ्यो भावभ्यस्तवो नमो नमः सभाभ्य सभापतिभ्यस्तवो नमो नमः नमः सोपतिभ्यस्तवो नमो नमः अव्याधीनिभ्यो विविध्यन्तिभ्यस्तवो नमो नमः उगाणिभ्यो संवृतिभ्यस्तवो नमो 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 गणेभ्यो गणपतिभ्यस्तवो नमो नमः भ्रातृभ्यो भ्रातृभ्यस्तवो नमो नमः नमो गुचेभ्यो गुचपतिभ्यस्तवो नमो नमः विरूपेभ्यो विशुष्पेभ्यस्तवो नमो नमः ओम नमः सेनाभ्यो सेनानीभ्यस्तवो नमो नमः रथिभ्यो रथिभ्यस्तवो नमो नमः शत्रुभ्यो संवृतिभ्यस्तवो नमो नमः माध्यभ्यो अर्भ्यभ्यस्तवो नमः नमः तद्भ्यो रथकारेभ्यो तवो नमो नमः नमो कुलालेभ्यो कर्मारेभ्यो तवो नमो नमः नमो निषादेभ्यो पुजिष्टेभ्यो तवो नमो नमः नमो सोनिभ्य मृगभ्यस्तवो नमो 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 सोभ्य सोपतिभ्यस्तवो नमो नमो दीर्घायुभ्य नमो सोभ्य सोपतिभ्यस्तवो नमो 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 भवाय रुद्राय सर्वाय सुमते नमो नैवाय सिद्धिगंधाय नमो कपर्धीने मुक्तयशाय नमो सखाय नमो हृदयाय शिविष्टाय नमो बृहस्पताय सुमते नमो भगवाय नमो नमो बृहस्पतिये नमो भक्ताय समुद्धे नमो ग्राय प्रमुखाय नमो आसवेत नमो आसवेतजिराय नमो सिद्धाय सिद्धाय नमो उर्माय नमो नमो नादयाय दिव्याय नमो ज्येष्ठाय कनिष्ठाय नमो देवाय नमो नमो बुद्धाय ओम नमः शुद्धाय तपतिसर्जाय नमः ओम जम्नाय नमः छन्नाय नमः शोकाय नमः सुनाय रुद्राय खल्याय नमो वन्याय कक्षाय सर्वाय परिसर्वाय नमः सुजनाय सुधाय नमः सुराय भवजिने नमः बर्मिने ओम नमः कविजिने परमिने वर्धिने नमः सुताय सुधनाय नमः दुर्भाय हननाय नमः दुष्टम्बे नमः प्रमुषाय नमः निसंगिने सुनिमते नमः तुखिने सविताय जिने नमः सविधाय सुधने नमः चित्ताय पत्याय नमः कृत्याय नित्याय नमः गुजाय सुधाय नमः वरदाय वसंताय नमः गुजाय भट्टाय नमः विद्याय गप्याय नमः विघाय विद्युताय नमः वर्षाय नमः वर्षाय नमः वाच्याय नमः रेश्माय नमः वास्तवाय वास्तुपाय नमः सोमाय रुद्राय नमः ताम्राय तरुणाय नमः संगवेत पशुपतये नमः उग्राय भीमाय नमः गिरवधाय दुरेवधाय नमः हस्त्रे हरियसे नमः वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय ओम नमः शंभवाय नमः भवाय नमः शंकराय नमः ईश्वराय नमः शिवाय शिवतराय ओम नमः पद्याय वाध्याय नमः पतरणाय तुरणाय नमः तीर्थाय कुल्याय नमः सस्वाय भेन्वाय नमः शिकत्याय नमः प्रभदाय नमः कृशिलाय घनाय गवर्धिने पुरस्ताय नमः प्रमथाय नमः ओम नमः वज्राय नमः दुष्टाय नमः कल्पाय नमः क्षम्याय नमः गहजाय नमः हृदयाय नमः विषाय नमः कट्टाय।